श्रीमद्भागवत तृतीय स्कंध अथ त्रयस्त्रिंशोऽध्याय मैत्रेय उवाच एवं निशम्य कपिलस्य वचो जनित्री साकर्दमस्य दयिताखिल देवहूतिः विस्रस्तमोहपटलातमभिप्रणम्य तुष्टावतत्त्वविषयाङ्कितसिद्धिभूमिम् देवहूतिरुवाच अथाप्यजोऽन्तः सलिले शयानं भूतेन्द्रियार्थात्ममयं वपुस्ते गुणप्रवाहं सदशेषबीजं दध्यौ स्वयं यज्जठराब्जजातः स एव विश्वस्य भवान् विधत्ते गुणप्रवाहेण विभक्तवीर्यः सर्गाद्यनीहो वितथाभिसन्धीरात्मेश्वरो तर्क्यसहस्रशक्तिः सत्त्वं भृतो मे जठरेण नाथ कथं नु यस्योदर एतदासीत् विश्वं युगान्ते वटपत्र एकः शेते स्म मायाशिशुरङ्घ्रिपानः त्वं देहतन्त्रः प्रशमाय पाप्मनाम् निदेशभाजाञ्च विभो विभूतये यथावतारास्तव सूकरादयस्तथा यमप्यात्मपथोपलब्धये यन्नामधेयश्रवणानुकीर्तनाद् यत्प्रह्वणाद्यत्स्मरणादपि क्वचित् श्वादोऽपि सद्यः सवनाय कल्पते कुतः पुनस्ते भगवन्नुदर्शनात् अहो बतश्वपचोतो गरीयान् यज्जिह्वाग्रे वर्तते नाम तुभ्यं ते पुस्तपस्ते जुहुवुः सस्नुरार्या ब्रह्मानुचुर्नाम गृणन्ति ये ते तन्त्वामहं ब्रह्मपरं पुमांसं प्रत्यक्स्रोतस्यात्मनि संविभाव्यं स्वतेजसाध्वस्तगुणप्रवाहम् वन्दे विष्णुं कपिलं वेदगर्भं मैत्रेय उवाच ईडितो भगवानेवं कपिलाख्यः परः पुमान् वाचा विक्लवयत्याह मातरं मातृवत्सलः कपिल उवाच मार्गेणानेन मातस्ते सुसेव्यो नोदिते न मे आस्थितेन परां काष्ठामचिरादवरोत्स्यसि श्रद्धस्त्वयि तन्मतं मह्यं जुष्टं यद्ब्रह्मवादिभिः येन मामभवं माया मृत्युमृच्छन्त्यतद्विदः मैत्रेय उवाच इति प्रदर्श्य भगवान् सतीं तामात्मनो गतिं स्वमात्रा ब्रह्मवादिन्या कपिलोऽनुमतो ययौ सा चापि तनयोक्तेन योगादेशेन योगयुक् तस्मिन्नाश्रम आपीडे सरस्वत्याः समाहिता अभीक्ष्णावगाह कपिशान् जटिलान् कुटिलालकान् आत्मानञ्चोग्रतपसा बिभ्रती चीरिणं कृशं प्रजापतेः कर्दमस्य तपो योगविजृम्भितं स्वगार्हस्थ्यमनौपम्यं प्रार्थ्यं वैमानिकैरपि पयः फेन निभाष्यय्या दन्ता रुक्मपरिच्छदः आसनानि च हैमानि सुस्पर्शास्तरणानि च स्वच्छस्फटिककूड्येषु महामारकतेषु च रत्नप्रदीपा आभान्ति ललनालत्नसंयुतः गृहोद्यानं कुसुमितै रम्यं बह्वमरद्रुमैः कूजद्विहङ्गमिथुनं गायन्मत्तमधुव्रतं यत्र प्रविष्टमात्मानं विबुधानुचरा जगुः वाप्यामुत्पलगन्धिन्यां कर्दमेनोपलालितम् हित्वा तदीप्सिततममप्याखण्डलयोषितां किञ्चिच्चकारवदनं पुत्रविश्लेषणातुरा वनं प्रव्रजिते पत्यावपत्यविरहातुरा ज्ञाततत्त्वाप्यभुन्नष्टे वत्से गौरिव वत्सला तमेव ध्यायति देवमपत्यं कपिलं हरिं बभुवाचिरतो वत्स निःस्पृहा तादृशे गृहे ध्यायति भगवद्रूपं यदाह ध्यानगोचरं सुतः प्रसन्नवदनं समस्तव्यस्तचिन्तया भक्तिप्रवाहयोगेन वैराग्येण बलीयसा
युक्तानुष्ठान जातेन ज्ञानेन ब्रह्महेतुना विशुद्धेन तदात्मानमात्मना विश्वतो मुखं स्वानुभूत्यातिरोभूत मायागुणविशेषणं ब्रह्मण्यवस्थितमतिर्भगवत्यात्मसंश्रये निवृत्तजीवापत्तित्वात् क्षीणक्लेशाप्तनिर्वृतिः नित्यारूढसमाधित्वात् परावृत्तगुणभ्रमा न सस्मार तदात्मानं स्वप्ने दृष्टमिवोत्थितः तद्देह परतः पोषोऽप्यकृशश्चाद्यसंभवात् बभौ मलैरवच्छन्नः सधूम इव पावकः स्वांगं तपो योगमयं मुक्तकेशं गतांबरं दैवगुप्तं बुभुदे वासुदेव प्रविष्टधीः एवं सा कपिलोक्तेन मार्गेणाचिरतः परम् आत्मानं ब्रह्मनिर्वाणं भगवन्तमवापः तद्वीरासीत् पुण्यतमं क्षेत्रं त्रैलोक्यविश्रुतं नाम्ना सिद्धपदं यत्र सा संसिद्धिमुपेयुषि तस्यास्तद्योगविधुतमार्त्यं मर्त्यमभूत्सरित् श्रोतसां प्रवरा सौम्य सिद्धिदा सिद्धसेविता कपिलोऽपि महायोगी भगवान् पितुराश्रमात् मातरं समनुज्ञाप्य प्रागुदीचीं दिशं ययौ सिद्धचारणगन्धर्वैर्मुनिभिश्चाप्सरोगणैः स्तूयमानः समुद्रेण दत्तार्हणनिकेतनः आस्ते योगं समास्थाय सांख्याचार्यैरभिष्टुतः त्रयाणामपि लोकानामुपशान्त्यै समाहितः एतन्निगदितं तात यत्पृष्टो हन्तवानघ कपिलस्य च संवादो देवहूत्याश्च पावनः य इदमनुशृणोति योऽभिधत्ते कपिलमुनेर्मतमात्मयोगगुह्यं भगवति कृतधीः सुपर्णकेतावुपलभते भगवत्पदारविन्दम् इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां तृतीयस्कन्धे कापिलेयोपाख्याने त्रयस्त्रिंशोऽध्यायः श्रीकृष्णार्पणमस्तु इति तृतीयस्कन्धः समाप्तः हरिः ओं तत्सत्।